क्षम्यताम्। वदतु। अत्र रवीन्द्रनाथस्य गृहं कुत्र अस्ति? कः रवीन्द्रनाथः? सः वित्तकोशे कार्यं करोति, उन्नतः अस्ति। न स्मरामि खलु। तस्य पत्रसङ्केतः अस्ति किम्? पत्रसङ्केतः एवमस्ति: गृहसङ्ख्या 14, तृतीयः उपमार्गः, गान्धीनगरम्। अहो, एषः द्वितीयः उपमार्गः अस्ति। तृतीयः उपमार्गः एतस्य समानान्तरमार्गः अस्ति। एवं वा? परन्तु तत्र फलकं न आसीत्। तत्तु सत्यमेव। भवान् मित्रस्य नाम किम् इति उक्तवान्? रवीन्द्रनाथ इति खलु? आम्। सः गृहस्य अभिज्ञानं किमपि उक्तवान् वा? अहो, इदानीं स्मृतवान्। तेन उक्तमासीत् यत् तस्य गृहस्य पुरतः कश्चन चम्पकवृक्षः अस्ति इति। तस्मिन् मार्गे सः एकः एव चम्पकवृक्षः अस्ति इत्यपि तेन उक्तम् आसीत्। ज्ञातम्। इदानीं ज्ञातम्। तद्गृहम् इतः समीपे एव अस्ति। प्रतिदिनं प्रातः यदा अहं भ्रमणाय गच्छामि तदा तस्य चम्पकवृक्षस्य पुष्पाणां सुगन्धं जिघ्रनेव गच्छामि। अतः सम्यक् एव जानामि। तत्र कथं गन्तव्यम्? एतस्य मार्गस्य अन्तपर्यन्तं गच्छतु। ततः दक्षिणतः पुनरपि प्रथमं दक्षिणतः गच्छतु। तत्र वामतः चतुर्थगृहमेव तत्। किम् अहम् आगत्य दर्शयामि वा? न आवश्यकम्। भवान् स्पष्टतया उक्तवान् खलु। अहं स्वयमेव गन्तुं शक्नोमि। धन्यवादः। स्वागतम्।